श्री महागणपति सहस्रनाम स्तोत्रम्। मुनिरुवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रह तत्पर। ब्रह्मोवाच देवः पूर्वं पुरारातः पुरत्रये जयोद्य मे अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल मनसा स विनिर्धार्य ददृशे विघ्नकारणम् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपायमपृच्छन् परिश्रमम् सन्तुष्टः पूजया शम्भोर्महागणपति स्वयं सर्वविघ्नप्रशमनं सर्वकामफलप्रदम्। ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य गणेश ऋषिणः महागणपतिर्देवता नानाविधानि छन्दांसि कुमिति बीजं तुंगमिति शक्तिः स्वाहा शक्तिरिति कीलकम्। सकल विघ्न विनाशन द्वारा श्री महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः गणेश्वरो गणक्रीडा इत्यन्मुष्टाभ्यां नमः कुमारगुरुरीशान इति तर्जनीभ्यां नमः ब्रह्मांड कुंभश्चिद्व्योमेति मध्यमाभ्यां नमः रक्तो रक्तांबरधर इत्यनामिकाभ्यां नमः सर्वसद्गुरु संसेव्य इति कनिष्ठिकाभ्यां नमः लुप्तविघ्नः स्वभक्तानामिति करतलकरपृष्ठाभ्यां नमः। अथ अंगन्यासः छन्दश्चन्दोद्भव इति हृदयाय नमः निष्कलो निर्मल इति शिरसे स्वाहा सृष्टिस्थितिलयं क्रीडा इति शिखाये वषट् ज्ञानं विज्ञानमानंद इति कवचाय हूँ अष्टांग योग फलभरुदिति नेत्रत्रयाय वोषट् अनंत शक्ति सहिता इत्यस्त्राय फट् भूर्भुवः स्वरोम इति दिग्बन्धः। अथ ध्यानम् गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। श्रीगणपतिरुवाच ओं गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लंबोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हैरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः सूरवरप्रदः महागणपतिर्बुद्धिप्रिय क्षिप्रप्रसादन रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरु सिंहवाहनो मोहिनीप्रियः कटंकटो राजपुत्रः साकलः सम्मितोमितः कुष्माण्डसां सम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित्प्रिय ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रिय हिरण्मय पुरान्तस्थ सूर्यमण्डलमध्यग कराहति ध्वस्त सिन्धुसलिल पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डली हारी वनमाली मनोमयः वैमुख्यः तदैत्यश्री पादाहतिजितक्षिति सद्योजातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणी नादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थित चित्रांगः श्यामदसनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थ पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिध्वजी देवदेवः स्मरः प्राणदीपको वायुकीलकः
विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बर इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भव शम्भुकोपः शम्भुहास्यभूमः शम्भुतेजाः शिवाशोकहारी गौरी सुखावहः उमांगमलजो गौरी तेजो भूमः स्वर्धुनीभवः यन्नकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुत्सृतः ब्रह्मांड कुंभश्चिद्व्योमभाल सत्यशिरोरुह जगज्जन्मलयोन्मेषनिमेषो ज्ञर्कसोमदुरुक् गिरीन्द्रैकरदो धर्माधर्मोष्टः सामबृंहितः ग्रहर्क्षदसनो वाणिजिह्वो वासवनासिकः भ्रूमध्य संस्थितकरो ब्रह्म विद्यामदोदक कुलाचलांसः सोमार्कघंटो रुद्रशिरोधरः नदीनदभुजः सर्पांगुलिकस्तारकानख व्योमनाभ्यः श्रीहृदयो मेरुपृष्ठो नवोदरः कुक्षिस्थैक्ष गन्धर्वरक्ष किन्नरमानुष पृथ्वीकटः सृष्टिलिङ्गः शैलोरुर्दस्रजानक पातालजन्घो मुनिपात्कालाङ्गुष्टस्त्रयीतनु ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चल हृत्पद्मकर्णिकाशाली वियत्केलिसरोवर सद्भक्त ध्यान निगड पूजावारि निवारित प्रतापी काश्यपो मंता गणको विष्टपी बलि यशस्वी धार्मिको जैता प्रथमः प्रमथेश्वरः चिंतामणिर्द्वीपपति कल्पद्रुमवनालय रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रय तीव्राशिरोद्धृतपदो ज्वालिनीमौलिलालित नन्दानन्दितपीठ श्रीर्भोगदो भूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रय तेजोवती शिरोरत्नं सत्यानित्यावतंसित सविघ्ननाशिनी पीठ सर्वशक्त्यम्बुजालय लिपि पद्मासनाधारो वह्निधामत्र्यालय उन्नत प्रपदो गूढ़गुल्फः संवृत पार्ष्णिक पीनजंगः श्लिष्टजानः स्थूलोरुः प्रोन्नमत्कटः निम्ननाभ्यः स्थूलकुक्षः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्टो लम्बनासिकः भग्नवामरस्तुङ्गसव्यदन्तो महाहननः ह्रस्वनेत्रत्रय शूर्पकर्णो निबिडमस्तकः स्तबकाकार कुंभाग्रो रत्नमौलिर्निरङ्कुश सर्पहारकटिसूत्र सर्पयज्ञोपवीतवान् सर्पकोटिरकटकः सर्पग्रेवेयकाङ्गद सर्पङ्कक्षोदराबन्ध सर्पराजोत्तरच्छन्त् रक्तो रक्तांबरधरो रक्तमालाविभूषण रक्तेक्षणो रक्तकरो रक्ततालवोष्टपल्लव श्वेतः श्वेतांबरधरः श्वेतमाला विभूषण श्वेतातपत्ररुचिर श्वेतचामर बीजित सर्वावयव संपूर्ण सर्वलक्षण लक्षित सर्वाभरण सौभाग्य सर्वशोभा समन्वित सर्वमंगल मांगल्य सर्वकारण कारणम सर्वदेववरः सारंगी बीजपूरी गदाधरः शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धन किरीटी कुंडली हारी वनमाली शुभांगदः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पासी धृतोत्पलः शालिमंजरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैकरो वसी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्री कंबुधरो विधृतांकुशमूलक करस्थाम्रफलश्च्यूतकलिकाभृत्कुठारवान् पुष्करस्थ स्वर्णघटी पूर्णत्नाभिवर्षक भारती सुंदरी नातो विनायकरति प्रिय महालक्ष्मी प्रियतम सिद्धलक्ष्मी मनोरमा रमा रमेश पूर्वांगो दक्षिणोमा महेश्वर महीवरा हवामांगो रतिकंदर्प पश्चिम आमोद मोद जननः सप्रमोद प्रमोदन संवर्धित महावृद्धिरुद्धि सिद्धि प्रवर्धन दंत सोमुख्य सुमुख कांति कंदलिताश्रय मदनावत्याश्रितांघ्री कृत वैमुख्य दुर्मुख विघ्न संपल्लवः पद्मः सर्वोन्नतं दद्रव विघ्नकृन्न चरणो द्राविणी शक्ति सत्कृत तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक्
మోహిని మోహనో భోగదాయిని కాంతిమండన కామిని కాంతవక్త్ర శ్రీరధిష్ఠిత వసుంధర వసుధారామదో నాదో మహాశంఖనిధి ప్రియ నమధ్వసుమతి మాలి మహాపద్మనిధిః ప్రభుః సర్వసద్గురు సంసేవ్య శోచిష్కేశహృదాశ్రయ ఈశానమూర్ధా దేవేంద్రసికః పవననందనః ప్రత్యుగ్రనయనో దివ్యో దివ్యాస్త్రశతపర్వధరు ఐరావతాది సర్వాసావారణో వారణప్రియః వజ్రాద్యస్త్రపరివారో గణచండ సమాశ్రయః జయాజయ పరికరో విజయా విజయావహ అజయార్చిత పాదాబ్జో నిత్యానందవనస్థిత విలాసినీకృతోల్లాస సౌందీ సౌందర్యమండితః అనంతానంత సుఖదః సుమంగళ సుమంగళః నానాశ్రయః క్రియాధార ఇచ్ఛాశక్తినిషేవిత సుభగా సంసృత పదో లలితాలలితాశ్రయ కామినీ పాలనః కామకామినీ కేలిలాలిత సరస్వత్యాశ్రయో గౌరీ నందనః శ్రీనికేతనః గురుగుప్తపదో వాచా సిద్ధో వాగీశ్వరీపతిః నళినీ కాముకో వామారామో జ్యేష్ఠా మనోరమః రౌద్రీ ముద్రిత పాదాబ్జో హుంబీజస్తుంగశక్తిక విశ్వాదిజన నత్రాణ స్వాహా శక్తిః సకీలకః అమృతాబ్ధికృతావాసో మదఘూర్ణితలోచనః ఉచ్చిష్టోచ్చిష్టగణకో గణేశో గణనాయకః సార్వకాలిక సంసిద్ధిర్నిత్యసేవ్యో దిగంబరః అనపాయో నంతదృష్టర ప్రమేయో జరామరః అనావిలో ప్రతిహతిరచ్యుతో మృతమక్షరః అప్రతర్క్యో క్షయో జయ్యో నాధారో నామయోమలః అమేయ సిద్ధిరద్వైతం ఘోరో గ్నిసమాననః అనాకారో విభూమ్యగ్నిబలఘనో వ్యక్తలక్షణః ఆధారపీఠమాధార ఆధారాధేయవర్జిత ఆఖుకేతన ఆశాపూరక ఆఖుమహారతః ఇక్షుసాగర మధ్యస్థ ఇక్షుభక్షణలాలస ఇక్షుచాపాతిరేక శ్రీరిక్షుచాపనిషేవిత ఇంద్రగోప సమాన శ్రీరింద్రనీల సమద్యుతి ఇందీవరదల శ్యామ ఇందుమండల మండితః ఇద్మప్రియ ఇడాభాగ ఇడావానిందిరాప్రియ ఇక్ష్వాకు విఘ్న విధ్వంసి ఇతి కర్తవ్యతేప్సిత ఈశాన మౌలిరీశాన ఈశాన ప్రియ ఈతిహ ఈషణాత్రయ కల్పాంత ఈహా మాత్ర వివర్జిత ఉపేంద్ర ఉడుభృన్మౌలిరుడునాదకర ప్రియ ఉన్నతానన ఉత్తుంగ ఉదార స్త్రిద సాగ్రణి ఊర్జస్వానుష్మలమద్ ఊహాపోహదురాసదః రుగ్యజున్హ సామనయన రుద్ధిసిద్ధి సమర్పక రుజుచిత్తైక సులభో రుణత్రయ విమోచనః లుప్త విఘ్నః స్వభక్తానాం లుప్తశక్త్యః సురద్విషా లుప్శ్రీర్విముఖార్చానాం లూతా విస్ఫోటనాసన ఏకారపీఠ మధ్యస్థ ఏకపాదకృతాసనః ఏజితాఖిల శ్రీరేధితాఖిల సంశ్రయ ఐశ్వర్యనిధిరైశ్వర్యమహి కాముష్మిక ప్రద ఐరమ్మద సమోన్మేష ఐరావత సమాననః ఓంకారవాచ్య ఓంకార ఓజస్వానౌషధీపతి ఔదార్యనిధిరోద్ధతైధైర్య ఔన్నత్యనః సమః అంకుశః సురనాగానామంకుశాకార సంస్థిత అన్హ సమస్త విసర్గాంతపదేషు పరికీర్తితః కమండలుధరః కల్పః కపర్ది కలభాననః కర్మ సాక్షి కర్మకర్త కర్మాకర్మఫలప్రద కదంబ గోలకాకారః కూష్మాండగణనాయక కారుణ్యదేహః కపిలః కదకః కటిసూత్రభృత్ ఖర్వః ఖడ్గప్రియః ఖడ్గః ఖాంతాంతహస్తః ఖనిర్మలః ఖల్వాటశృంగనిలయ ఖట్వాంగీ ఖదురాసదః గుణాఢ్యో గహనో గద్యో గద్యపద్యసుధార్ణవ గద్యగాన ప్రియో గర్జో గీతగీర్వాణపూర్వజ గుహ్యాచారరతో గుహ్యో గుహ్యాగమనిరూపిత గుహాశయో గుడాబ్ధిస్థో గురుగమ్యో గురుర్గురుః ఘంటాఘర్ ఘరికామాలి ఘటకుంభో ఘటోదరః నకారవాచ్యో మాకారో మకారాకార సుండభృత్ చండశ్చండేశ్వర్శ్చండీ చండేశ్చండ విక్రమ చరాచర పితా చింతామణిశ్చర్వణలాలస ఛందశ్చందోద్భవశ్చందో దుర్లక్ష్యశ్చంద విగ్రహ జగద్యో నిర్జగత్ సాక్షి జగదీశో జగన్మయః
जप्यो जप परो जाप्यो जिह्वा सिंहासन प्रभु स्रवद्गंडोल सद्धानधंकारि भ्रमराकुल टंकार स्फार सम्राष्टंकार मणिनूपुर तद्वयी पल्लवांतस्थ सर्वमंत्रेषु सिद्धिदः डिंडिमुंडो डाकिनीसो डामरो डिंडिम प्रियः डक्कानिनादमुदितो ढौंको डुंढि विनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपिता तारकांतर संस्थानस्तारकस्तारकांतक स्थाणुः स्थाणुप्रियः स्थाता स्थावरं जंगमं जगत् दक्षेण न प्रमथनो दाता दानं दमोदया दयावान् दिव्य विभवो दंडभृद्दंडनायक दंत प्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्वीपघटो देवार्धनरुग जाकृति धनं धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैक प्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनि प्रकृति चीत्कारो ब्रह्मांडावलि मेखला नंद्यो नंदिप्रियो नादो नाद मध्य प्रतिष्ठिता निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परम व्योम परम धाम परमात्मा परम पदम परात्परः पशुपतिः पशुपास विमोचनः पूर्णानंदः परानंदः पुराण पुरुषोत्तम पद्म प्रसन्नवदन प्रणतानाननासन प्रमाण प्रत्ययातीत प्रणतार्ति निवारण फणिहस्तः फणिपतः फूत्कारः फणितप्रियः बाणार्चितांघ्रियुगलो बालकेलिकुतूहली ब्रह्म ब्रह्मार्चित पदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रिय बृहन्नादाग्रे चीत्कारो ब्रह्मांडावलि मेखला भ्रूक्षे पदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मंत्रो मंत्रपतिर्मंत्री मदमत्तो मनोमयः मेखलाहीश्वरो मंदगतिर्मंदनभेक्षण महाबलो महावीर्यो महाप्राणो महामनाः यन्नो यन्नपतिर्यन्न गोप्ता यन्न फलप्रदः यशस्करो योगगम्यो यान्निको याजकप्रियः रसो रसप्रियो रस्यो रंजको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः लासप्रियो लास्यपरो लाभकृल्लोकविसृता वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारण विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्म समप्राप्यः शम्भुशक्तिगणेश्वर शास्ता शिखाग्रनिलयः शरण्यः शम्बरेश्वरः षडऋतुकुसुमसृग्वी षडाधारः षडक्षरः संसार वैद्यः सर्वन्नः सर्वभेषज भेषजम् सृष्टिस्थितिलयं क्रीडा सुरकुंजर भेदकः सिंदूरित महाकुंभ सदसद्भक्तिदायक साक्षी समुद्र मदनः स्वयं वेद्यः स्वदक्षिणः स्वतंत्रः सत्यसंकल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीसो हवनं हव्यकव्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखामन्त्रमध्यग क्षेत्राधिपः क्षमाभर्ता क्षमा क्षमपरायण क्षिप्रक्षेमकर क्षेमानन्दः क्षोणीसुरद्रुम धर्मप्रदो तदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रद आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववस्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तंभो रुष्टचित्तप्रसादन पराभिचारसमनो दुन्हकः बन्धमोक्षदः लवस्त्रुटः कलाकाष्ठा निमेषस्तत्परक्षण घटी मुहूर्तः प्रहरो दिवा नक्तमहर्निशम् पक्षो मासर्त्वयनाब्दयुगं कल्पो महालयः रासिस्तारा तिथिर्योगो वारः करणमंसकम् लग्नं होरा कालचक्रं मेरुः सप्तर्षियो ध्रुवः
राहुर्मन्दः कविर्जीवो बुधो भौमः शिशिरविः कालः सृष्टः स्थितिर्विश्वं स्थावरं जंगमं जगत् भूरापोऽग्निर्मरुद्व्योमाहंकृति प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः त्रिदशः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्ध विद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः सांख्यं पातंजलं योगं पुराणानि श्रुत्यः स्मृत्यः वेदांगानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गांधर्वं काव्यनाटकम् वैखानसं भागवतं मानुषं पांचरात्रकम् शैवं पाशुपतं कालामुखं भैरवशासनम् शाक्तं वैनायकं सौरं जैनमार्हत्संहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनम् बंधो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा स्रोषट् वोषट् वषन् नमः ज्ञानं विज्ञानमानन्दो बोधः संवित्समो समः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एको नैकस्वरूपधृक् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायक त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिस्त्रिलोचन चतुर्विधवचो वृत्ति परिवृत्ति प्रवर्तक चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः चतुर्विधोपायमश्चतुर्वर्णाश्रमाश्रय चतुर्धी पूजन प्रीतश्चतुर्धी तिथि संभव पंचाक्षरात्मा पंचात्मा पंचास्यः पंचकृत्तमः पंचाधारः पंचवर्णः पंचाक्षरपरायणः पंचतालः पंचकरः पंचप्रणवमातृकः पंचब्रह्ममय स्फूर्ति पंचावरणवारितः पंचभक्षप्रियः पंचबाणः पंचशिखात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारित षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदोरः षट्कर्मा षड्गुणः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डल सप्तस्वर्लोकमुकुट सप्तसप्तिवरप्रद सप्तांगराज्यसुखद सप्तर्षिगणवदित सप्तच्छन्दोनिधि सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासार सप्तमातृनिषेवित सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभरुदष्टपत्राम्बुजासन अष्टशक्तिसमान श्रीरष्टैश्वर्यप्रवर्धन अष्टपीठोपपीठ श्रीरष्टमातृसमावृत अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रिय अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायक नवनागासनाध्यासी नवनिध्यनुशासित नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनादमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवित नवरत्नविचित्रांगो नवशक्तिशिरोद्धरुत दशात्मको दशभुजो दशदिक्पतिवन्दित दशाध्यायो दशप्राणो दशेन्द्रियनियामक दशाक्षरमहामन्त्रो दशासाव्यापि विग्रह एकादशमहारुद्रैस्तुतश्चैकादशाक्षर द्वादशद्विदशाष्टादिदोर्दण्डास्त्रनिकेतन त्रयोदशभिदाभिन्नो विश्वेदेवाधिदेवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभु चतुर्दशाद्यविद्याढ्यश्चतुर्दशजगत्पति साम पञ्चदशः पञ्चदशईशितांशु निर्मला तिथि पञ्चदशाकारस्तिद्या पञ्चदशार्चितः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मक कला सप्तदशी सप्तदश सप्तदशाक्षर
अष्टादश द्वीपपतिरष्टादश पुराणकृत् अष्टादश ओषधि सृष्टिरष्टादश विधि स्मृतः अष्टादश लिपि व्यष्टि समष्टि नानकोविदा अष्टादशान्न संपत्तिरष्टादश विजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लव चतुर्विंशति तत्त्वात्मा पंचविंशाखय पुरुष सप्तविंशति तारेस सप्तविंशति योगकृत् द्वात्रिंशत् भैरवाधीशश्चतुस्त्रिंशन् महाह्रद षट्त्रिंशत् तत्त्व संभूतिरष्टत्रिंशत् कलात्मक पंचाशद् विष्णुशक्तिस पंचाशन् मातृकालय द्विपंचाशद्वपुश्रेणी त्रिषष्ट्यक्षर संश्रय पंचाशदक्षर श्रेणी पंचाशद् रुद्र विग्रह चतुष्षष्टि महासिद्धियोगिनी वृंदवदित नमदे कोन पंचाशन्मरुद्वर्ग निरर्गल चतुष्षष्ट्यर्ध निर्णेता चतुष्षष्टि कलानिधि अष्टषष्टि महातीर्थ क्षेत्र भैरव वंदिता चतुर्नवति मंत्रात्मा षण्वत्यधिक प्रभु शतानंदः शतधृतः शतपत्रायते क्षण शतानीकः शतमखः शतधारावरायुधः सहस्रपत्र निलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्य सहस्राक्षबलापः दशसहस्रफणिभृत्फणिराजकृतासन अष्टाशीति सहस्राद्य महर्षि स्तोत्र पाठित लक्षाधारः प्रियाधारो लक्षाधार मनोमयः चतुर्लक्ष जप प्रीतश्चतुर्लक्ष प्रकाशक चतुरशीति लक्षाणां जीवानां देह संस्थितः कोटि सूर्य प्रतीकास कोटि चंद्रांशु निर्मल शिवोद्भवाद्यष्ट कोटि वैनायक धुरंधर सप्तकोटि महामंत्र मंत्रितावयवद्युति त्रयस्त्रिंशत् कोटि सुर श्रेणी प्रणत पादुक अनंत देवता सेव्यो ह्यनंत शुभदायकः अनंत नामानंत श्रीरनंतो अनंत सौख्यदः अनंत शक्ति सहितो ह्यनंत मुनि संस्तुत इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतः कांतः सौभाग्यमभिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्सम्मननं विश्वसंवादो वेदपाटवम् सभा पाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपाद् भवेत् वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते राण्डो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वस्यार्धे सदासस्तस्य जायते धर्मार्धकाम मोक्षाणामनायासेन साधनम् साकिनीडाकिनीरक्षोयक्षग्रह भयापहम् साम्राज्य सुखदं सर्वसपत्नमदमर्दनम् समस्तकलह ध्वंसी दग्ध बीज प्ररोहणम् दुन्ह स्वप्न समनम् क्रुद्ध स्वामी चित्त प्रसादनम् षड्वर्गाष्ट महासिद्धि त्रिकालनान कारणम् परकृत्य प्रसम परचक्र प्रमर्दनम् संग्राम मार्गे सवेशामिदमेकं जयावहम् सर्ववन्ध्यत्वदोषघ्नं गर्भरक्षैक कारणम् पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदम् देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गेहं जहाति श्रीर्यत्रायं जप्यते स्तवः क्षयकुष्ठ प्रमेहार्स भगंधर विशूचिका गुल्मं क्लीहानं समानमतिसारं महोदरम् कासं श्वासमुदावर्तं शूलं सोफामयोदरम् शिरोरोगं वमिं हिक्कां गण्डमालामरोचकम् वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तु विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगदोषादिसंभवम् सर्वं प्रशमयत्यासु स्तोत्रस्यास्य सकृज्जपः प्राप्यते स्य जपात् सिद्धः स्त्रीशूद्रैः पतितैरपि
सहस्रनाम मंत्रो यम जपितव्यः शुभाप्तये। महागणपतेः स्तोत्रं सकामः प्रजपन्निदम्। इच्छया सकलान् भोगानुपभुज्यः पार्थिवान्। मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमै। चंद्रेन्द्र भास्करोपेन्द्र ब्रह्म सर्वादिसद्मसु। कामरूपः कामगतः कामदः कामदेश्वरः। भुक्त्वा यथेप्सितान् भोगानभीष्टै सह बन्धुभ्यः। गणेशानुचरो भूत्वा गणो गणपतिप्रियः। नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः। शिवाभ्यां कृपया पुत्रनिर्विशेषं च लालितः। शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः। जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते। निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः। योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंयुता। निरन्तरे निराबाधे परमानन्दसंनिते। विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते। लीनो वैनायके धाम्नि रमते नित्यनिर्वृते। यो नामभिर्हुतैर्दत्तै पूजयेदर्चये नर। राजानो वस्यतां यान्ति रिपवो यान्ति दासताम्। तस्य सिद्ध्यन्ति मन्त्राणां दुर्लभाश्चेष्टसिद्धये। मूलमन्त्रादपि स्तोत्रमिदं प्रियतमं मम। नभस्ये मासी शुक्लायां चतुर्ध्यां मम जन्मनि। दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत्। अष्टद्रव्यैर्विशेषेण कुर्यात् भक्तिसुसंयुता। तस्येप्सितं धनं धान्यमैश्वर्यं विजयो यशः। भविष्यति न संदेहः पुत्रपौत्रादिकं सुखम्। इदं प्रजपितं स्तोत्रं पठितं श्रावितं श्रुतं। व्याकृतं चर्चितं ध्यातं विमृष्टं भिवन्दितम्। इहामुत्र च विश्वेषां विश्वैश्वर्यप्रदायकम्। स्वच्छन्दचारिणाप्येष येन सन्धार्यते स्तवः। स रक्ष्यते शिवोद्भूतैर्गणैरध्यष्टकोटिभिः। लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत्। तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम्। दानैरशेषैरखिलैर्व्रतैश्च तीर्थैरशेषैरखिलैर्मुखैश्च। न तत्फलं विन्दति यद्गणेशसहस्रनामस्मरणेन सद्य। श्री गणेश अष्टोत्तर शतनामावली। ओम गजाननाय नमः। ओम गणाध्यक्षाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। ओम द्विमातुराय नमः। ओम द्विमुखाय नमः। ओम प्रमुखाय नमः। ओम सुमुखाय नमः। ओम कृतिने नमः। ओम सुप्रदीपाय नमः। ओम सुखनिधये नमः। ओम सुराध्यक्षाय नमः। ओम सुरारिघ्नाय नमः। ओम महागणपतये नमः। ओम मान्याय नमः। ओम महाकालाय नमः। ओम महाबलाय नमः। ओम हेरंबाय नमः। ओम लंबजठराय नमः। ओम ह्रस्वग्रीवाय नमः। ओम महोदराय नमः। ओम मदोत्कटाय नमः। ओम महावीराय नमः। ओम मंत्रिणे नमः। ओम मंगलस्वराय नमः। ओम प्रमदाय नमः। ओम प्रथमाय नमः। ओम प्राणाय नमः। ओम विघ्नकर्त्रे नमः। ओम विघ्नहंत्रे नमः। ओम विश्वनेत्रे नमः। ओम विराटपतये नमः। ओम श्रीपतये नमः। ओम वाक्पतये नमः। ओम शृंगारिणे नमः। ओम अश्रितवत्सलाय नमः। ओम शिवप्रियाय नमः। ओम शीघ्रकारिणे नमः। ओम शाश्वताय नमः। ओम बलाय नमः। ओम बलोत्थिताय नमः। ओम भवात्मजाय नमः। ओम पुराणपुरुषाय नमः। ओम पूष्णे नमः। ओम पुष्करोत्क्षिप्तवारिणे नमः। ओम अग्रगण्याय नमः।
ओम अग्रपूज्याय नमः। ओम अग्रगामिने नमः। ओम मंत्रकृते नमः। ओम चामीकर प्रभाय नमः। ओम सर्वाय नमः। ओम सर्वोपास्याय नमः। ओम सर्वकर्त्रे नमः। ओम सर्वनेत्रे नमः। ओम सर्वसिद्धि प्रदाय नमः। ओम सर्वसिद्धये नमः। ओम पंचहस्ताय नमः। ओम पार्वतीनंदनाय नमः। ओम प्रभवे नमः। ओम कुमार गुरवे नमः। ओम अक्षोभ्याय नमः। ओम कुंजरासुर भंजनाय नमः। ओम प्रमोदाय नमः। ओम मोदक प्रियाय नमः। ओम कांतिमते नमः। ओम धृतिमते नमः। ओम कामिने नमः। ओम कपित्तवन प्रियाय नमः। ओम ब्रह्मचारिणे नमः। ओम ब्रह्मरूपिणे नमः। ओम ब्रह्मविद्यादि दानभुवे नमः। ओम जिष्णवे नमः। ओम विष्णुप्रियाय नमः। ओम भक्त जीविताय नमः। ओम जित मन्मधाय नमः। ओम ऐश्वर्य कारणाय नमः। ओम जायसे नमः। ओम यक्ष किन्नर सेविताय नमः। ओम गंगा सुताय नमः। ओम गणाधीशाय नमः। ओम गंभीर निनदाय नमः। ओम वटवे नमः। ओम अभीष्ट वरदायिने नमः। ओम ज्योतिषे नमः। ओम भक्त नितये नमः। ओम भावगम्याय नमः। ओम मंगल प्रदाय नमः। ओम अव्वक्ताय नमः। ओम अप्राकृत पराक्रमाय नमः। ओम सत्य धर्मिणे नमः। ओम सखये नमः। ओम सरसाम्बुनितये नमः। ओम महेशाय नमः। ओम दिव्यांगाय नमः। ओम मणिकिंकिणी मेखालाय नमः। ओम समस्त देवता मूर्तये नमः। ओम सहिष्णवे नमः। ओम सततोत्थिताय नमः। ओम विघातकारिणे नमः। ओम विश्वदृशे नमः। ओम विश्वरक्षाकृते नमः। ओम कल्याण गुरवे नमः। ओम उन्मत्त वेशाय नमः। ओम अपराजिते नमः। ओम समस्त जगदाधाराय नमः। ओम सर्वैश्वर्य प्रदाय नमः। ओम आक्रांत चिदचित प्रभवे नमः। ओम श्री विघ्नेश्वराय नमः। श्री गणेश अष्टोत्तर शतनाम स्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कंदाग्रजो व्ययपूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्वच्छिदिन्द्र श्रीप्रदो वाणीप्रदो व्ययः। सर्वसिद्धिप्रदः सर्वतनय सर्वरीप्रियः। सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिव। शुद्धो बुद्धिप्रिशान्तो ब्रह्मचारी गजाननः। द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशन। एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुत। लंबोदरस्सूर्पकर्णो हरर्ब्रह्म विदुत्तमः। कालो ग्रहपतिः कामी सोमसूर्याग्निलोचन। पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः। अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुज। बीजपूरफलासक्तो वरदः शाश्वतः कृति। द्विजप्रियो वीतभयो गदी चक्रीक्षचापधम्। श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः। कुलाद्रिभेत्ता जटिलः कलिकल्मषनाशनः। चन्द्रचूडामणिः कान्तः पापहारी समाहितः। अश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायक। शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः। ज्ञानी दयायुतो दान्तो ब्रह्मद्वेष विवर्जित। प्रमत्तदैत्यभयद श्रीकण्ठो विबुधेश्वरः। रमार्चितो विधिर्नागराजैर्नोपवीतवान्। स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः परः।
स्थूलतुण्डोग्रनिर्धीरो वागीससिद्धिदायक दूर्वा बिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानस स्वलावण्यसुधासारो जितमन्मथ विग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायक अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते। श्री नारद पुराणे संकटनाशन श्री गणेश स्तोत्रम्। नारदोवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्धकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादश एतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकारकं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकटनाशन श्री गणेश स्तोत्रम संपूर्णम्। बहुरूप श्री गणपति ध्यान श्लोकालु। श्री बाल गणपति ध्यानम्। करस्थ कदलीचूतपनसेक्षक मोदकम् बालसूर्यमिमं वन्दे देवं बालगणाधिपम्। श्री तरुण गणपति ध्यानम्। पाशाङ्कुशापूपकपिद् जम्बू स्वदन्तसालीक्ष्मपि स्वहस्तैः धत्ते सदा यस्तरुणारुणाभः पायात्स युष्मांस्तरुणो गणेशः। श्री भक्त गणपति ध्यानम्। नालिकेराम्रकदलीगुडपायसधारिणम् शरच्चन्द्राभवपुषं भजे भक्तगणाधिपम्। श्री वीरगणपति ध्यानम्। बेतालशक्तिसरकार्मुकचक्रखड्ग खट्वाङ्गमुद्गरगदाङ्कुशनागपाशान् शूलं च कुन्तपरशुध्वजमुद्वहन्तम् वीरं गणेशमरुणं सततं स्मरामि। श्री शक्तिगणपति ध्यानम्। आलिङ्ग्य देवीं हरिताङ्गयष्टिं परस्पराश्लिष्टट्टि प्रदेशम् सन्ध्यारुणं पाशश्रूणि वहन्तम् भयापहं शक्तिगणेशमीडे। श्री द्विजगणपति ध्यानम्। यं पुस्तकाक्ष गुणदण्डकमण्डलु श्री विद्योतमानकरभूषणमिन्दुवर्णम् स्तम्भैर्मानं चतुष्टये शोभमानम् त्वां यः स्मरेद्विजगणाधिपते स धन्यः। श्री सिद्धगणपति ध्यानम्। पक्वचूतफलपुष्पमञ्जरी इक्षुदण्डतिलमोदकैः सह उद्वहन् परशुमस्तु ते नमः। श्री समृद्धियुत हेमपिङ्गळः। श्री उच्चिष्टगणपति ध्यानम्। नीलाब्जदाडिनी वीणाशाली गुञ्जाक्ष सूत्रकम् दधदुच्चिष्टना मायं गणेशः पातु मेचकः। प्रकान्तरेण सारियो निरसास्वादलोलुपं काममोहितम्। श्री विघ्नगणपति ध्यानम्। शङ्खैक्षुचापकुसुमेषु कुठारपास चक्रस्वदन्तसृणिमञ्जरी कासरौघैः पाणिसृतैः परिसमीहितभूषण श्री विघ्नेश्वरो विजयते तपनीय गौरः। श्री क्षिप्रगणपति ध्यानम्।
दंतकल्पलता पासरत्न कुंभाकुशोज्ज्वलम् बंधुककमनीयाभं ध्यायेत् क्षिप्रगणाधिपम् श्रीहेरम्बगणपति ध्यानम् अभयवरदहस्तः पासदन्ताक्षमाला शृणिपरसुदधानो मुद्गरं मोदकं च फलमधिगतसिंह पंचमातंगवक्त्रो गणपति रतिगौरः पातु हेरम्बनामा श्री लक्ष्मी गणपति ध्यानम् बिभ्राणः सुकबीजपूरकमिलन माणिक्य कुंभाकुशा पासन कल्पलतां च खड्गविलसज्ज्योतिस्सुधानिर्झर श्यामे नात्तसरोरुहेण सहितं देवीद्वयं चान्तिके गौरांगो वरदानहस्तसहितो लक्ष्मी गणेशोऽवता श्री महागणपति ध्यानम् हस्त्रीन्द्राननमिन्दुचूडमर्णच्छायं त्रिनेत्रं रसा दासलिष्टं प्रियया सपद्मकरया स्वांकस्थया सन्ततम् बीजापूरगदेक्षुकार्मुकलसच्चक्राब्जपासोत्पला व्रीह्यग्रस्वविशानरत्नकलशान् हस्तैर्वहन्तं भजे श्री विजय गणपति ध्यानम् पाशाङ्कुशस्वदन्ताम्रफलवानाखुवाहना विघ्नं निहन्तु नः सर्वं रक्तवर्णो विनायकः श्री नृत्यगणपति ध्यानम् पाशाङ्कुशापूपकुठारदन्ता चञ्चत्कराक्लुप्तवराङ्गुलीकम् पीतप्रभं कल्पतरोरधस्थम् भजामि नृत्योपपदं गणेशम् श्री गणेश पंचाक्षरी पंचरत्नम स्तोत्रम मुदा करात्त मोदकं सदा विमुक्ति साधकं कडाधरावतंसकं विलासिलोक रक्षकं अनायकैक नायकं विनाशितेभ दैत्यकं नतासुभासु नासकं नमामि तं विनायकं नते तराति भीकरं नवोदितार्क भास्वरं नमत्सुरारि निर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरंतरं समस्त लोक शंकरं निरस्त दैत्य कुंजरं दरेतरोदरं वरं वरेभ वक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं अकिंचनार्ति मार्जनं चिरंतनोक्ति भाजनं पुरारि पूर्व नंदनं सुरारि गर्व चर्वणं प्रपंच नास भीषणं धनंजयादि भूषणं कपोल दानवारणं भजे पुराण वारणं नितांत कांति दंत कांति मंत कांति कात्मजं अचिंत्य रूपमंत हीन मंतराय कृंतनं हृदंतरे निरंतरं वसंतमेव योगिना तमेकदंतमेव तं विचिंतयामि संततम् फलश्रुति महागणेश पंचरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेशरम् अरोगताम् अदोषतां सुसाहितीं सुपुत्रतां समाहितायरष्टभूतिमभ्युपैति सोचरात् इति श्री शंकराचार्य विरचितं गणेश पंचाक्षरी पंचरत्नं संपूर्णम्। श्री महागणपति सहस्रनाम स्तोत्रम् मुनिरुवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रह तत्पर ब्रह्मोवाच देवः पूर्वं पुरारातः पुरत्रये जयोद्य मे अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल मनसा स विनिर्धार्य ददृशे विघ्नकारणम् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपायमपृच्छन् परिश्रमम् सन्तुष्टः पूजया शम्भोर्महागणपति स्वयं सर्वविघ्नप्रशमनं सर्वकामफलप्रदम् ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य गणेश ऋषिणः महागणपतिर्देवता नानाविधानि छन्दांसि कुमिति बीजं तुंगमिति शक्तिः स्वाहा शक्तिरिति कीलकम्। सकल विघ्न विनाशन द्वारा श्री महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः
अथ करन्यासः गणेश्वरो गणक्रीडा इत्यन्मुष्टाभ्यां नमः कुमारगुरुरीसाना इति तर्जनीभ्यां नमः ब्रह्माण्डकुम्भश्चिद्व्योमेति मध्यमाभ्यां नमः रक्तो रक्तांबरधर इत्यनामिकाभ्यां नमः सर्वसद्गुरुसंसेव्य इति कनिष्ठिकाभ्यां नमः लुप्तविघ्नः स्वभक्तानामिति करतलकरपृष्ठाभ्यां नमः अथ अङ्गन्यासः छन्दश्चन्दोद्भव इति हृदयाय नमः निष्कलो निर्मल इति शिरसे स्वाहा सृष्टिस्थितिलयं क्रीडा इति शिखाये वषट् ज्ञानं विज्ञानमानंद इति कवचाय हूँ अष्टांग फलभरुदिति नेत्रत्रयाय वोषट् अनंत शक्ति सहिता इत्यस्त्राय फट् भूर्भुवः स्वरोम इति दिग्बन्धः अथ ध्यानम् गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम् बृहदधरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशम् पशुपतिसुतमीशं विघ्नराजं नमामि। श्रीगणपतिरुवाच ओं गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः सूरवरप्रदः महागणपतिर्बुद्धिप्रिय क्षिप्रप्रसादन रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनासनः कुमारगुरुरीसानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरु सिंहवाहनो मोहिनीप्रियः कटंकटो राजपुत्रः साकलः सम्मितोमितः कूष्माण्डसां सम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित्प्रिय ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रिय हिरण्मय पुरान्तस्थ सूर्यमण्डलमध्यग कराहति ध्वस्त सिन्धुसलिल पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डली हारी वनमाली मनोमयः वैमुख्यः तदैत्यश्री पादाहतिजितक्षिति सद्योजातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणी नादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थित चित्रांगः श्यामदसनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थ पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिध्वजी देवदेवः स्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बर इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भव शम्भुकोपः शम्भुहास्यभूमः शम्भुतेजाः शिवाशोकहारी गौरी सुखावहः उमांगमलजो गौरी तेजोभूमः स्वर्धुनीभवः यन्नकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुत्सृतः ब्रह्माण्डकुम्भश्चिद्व्योमभाल सत्यशिरोरुह जगज्जन्मलयोन्मेषनिमेषो ज्ञर्कसोमदुरुक् गिरीन्द्रैकरदो धर्माधर मोष्टः सामबृंहितः ग्रहर्क्षदसनो वाणिजिह्वो वासवनासिकः भ्रूमध्य संस्थितकरो ब्रह्म विद्यामदोदक कुलाचलां सह सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिकस्तारकानख व्योमनाभ्यः श्रीहृदयो मेरुपृष्ठो नवोदरः कुक्षिस्थैक्ष गन्धर्वरक्ष किन्नरमानुष
पृथ्वीकटः सृष्टिलिङ्गः शैलोरुर्दस्रजानक पातालजन्घो मुनिपात्कालाङ्गुष्टस्त्रयीतनु ज्योतिर्मण्डललाङ्गूलो हृदयालान निश्चल हृत्पद्मकर्णिकाशाली वियत्केलि सरोवर सद्भक्त ध्यान निगड पूजावारि निवारित प्रतापी काश्यपो मंता गणको विष्टपी बलि यशस्वी धार्मिको जैता प्रथमः प्रमथेश्वरः चिंतामणिर्द्वीपपति कल्पद्रुमवनालय रत्नमंडप मध्यस्थो रत्नसिंहासनाश्रय तीव्रा शिरोद्धरुतपदो ज्वालिनी मौलिलालित नंदानंदित पीठ श्रीर्भोगदो भूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रय तेजोवती शिरोरत्नं सत्यानित्यावतंसित सविघ्ननाशिनी पीठ सर्वशक्त्यंबुजालय लिपि पद्मासनाधारो वह्निधामत्र्यालय उन्नत प्रपदो गूढ़गुल्फः संवृत पार्ष्णिक पीनजंगः श्लिष्टजानः स्थूलोरुः प्रोन्नमत्कटः निम्ननाभ्यः स्थूलकुक्षः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्टो लम्बनासिकः भग्नवामरत्स्तुङ्गसव्यदन्तो महाहनः ह्रस्वनेत्रत्रय शूर्पकर्णो निबिडमस्तकः स्तबकाकार कुंभाग्रो रत्नमौलिर्निरङ्कुश सर्पहारकटिसूत्र सर्पयन्नोपवीतवान् सर्पकोटिरकटकः सर्पग्रेवेयकाङ्गद सर्पङ्कक्षोदराबन्ध सर्पराजोत्तरच्छन्त् रक्तो रक्तांबरधरो रक्तमाला विभूषण रक्तेक्षणो रक्तकरो रक्ततालवोष्टपल्लव श्वेतः श्वेतांबरधरः श्वेतमाला विभूषण श्वेतातपत्ररुचिर श्वेतचामर बीजित सर्वावयव संपूर्ण सर्वलक्षण लक्षित सर्वाभरण सौभाग्य सर्वशोभा समन्वित सर्वमंगल मांगल्य सर्वकारण कारणम सर्वदेववरः सांगी बीजपूरी गदाधरः शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धन किरीटी कुंडली हारी वनमाली शुभांगदः इक्षुचापधरः शूली चक्रपाणः सरोजभृत् पासी धृतोत्पलः शालिमंजरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैकरो वसी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्री कंबुधरो विधृतांकुशमूलक करस्थाम्रफलश्च्यूतकलिकाभृत्कुठारवान् पुष्करस्थ स्वर्णघटी पूर्णत्नाभिवर्षक भारती सुंदरी नातो विनायकरति प्रिय महालक्ष्मी प्रियतम सिद्धलक्ष्मी मनोरमा रमा रमेश पूर्वांगो दक्षिणो मा महेश्वर महीवरा हवामांगो रतिकंदर्प पश्चिम आमोद मोद जननः सप्रमोद प्रमोदन संवर्धित महावृद्धिरुद्धि सिद्धि प्रवर्धन दंत सौमुख्य सुमुख कांति कंदलिताश्रय मदनावत्याश्रितांघ्री कृत वैमुख्य दुर्मुख विघ्न संपल्लवः पद्मः सर्वोन्नतं दद्रव विघ्नकृन्न चरणो द्राविणी सिक्ति सत्कृत तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कांतिमंडन कामिनी कांतवक्त्र श्रीरधिष्ठित वसुंधर वसुधारा मदो नादो महाशंखनिधि प्रिय नमध्व सुमती माली महापद्मनिधः प्रभुः सर्वसद्गुरु संसेव्य सोचिष्केश हृदाश्रय ईशान मूर्धा देवेन्द्रसिकः पवननंदनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशत पर्वधरु ऐरावतादि सर्वासावारणो वारणप्रियः वज्राद्यस्त्र परिवारो गणचंड समाश्रयः जयाजय परिकरो विजया विजयावः अजयाचित पादाब्जो नित्यानंदवनस्थित विलासिनी कृतोल्लास सौंदी सौंदर्य मंडितः अनंतानंत सुखदः सुमंगल सुमंगलः ज्ञानाश्रयः क्रियाधार इच्छा शक्ति निषेवित सुभगा संसृत पदो ललिता ललिताश्रय कामिनी पालनः काम कामिनी के लिलालित सरस्वत्याश्रयो गौरी नंदनः श्रीनिकेतनः गुरुगुप्त पदो वाचा सिद्धो वागीश्वरीपतिः
नलिनी कामुको वामारामो ज्येष्ठा मनोरमः रौद्री मुद्रित पादाब्जो हुंबीजस्तुंग शक्तिक विश्वादिजन नत्राण स्वाहा शक्त्यः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्चिष्टोच्चिष्टगणको गणेशो गणनायकः सार्वकालिक संसिद्धिर्नित्य सेव्यो दिगंबरः अनपायो नंतदृष्टर प्रमेयो जरामरः अनाविलो प्रतिहतिरच्युतो मृतमक्षरः अप्रतर्क्यो क्षयो जयो नाधारो नाम योमलः अमेय सिद्धिरद्वैतं घोरो ग्निसमाननः अनाकारो विभूम्यग्निबलघनो व्यक्तलक्षणः आधारपीठमाधार आधाराधेयवर्जित आखुकेतन आशापूरक आखुमहारतः इक्षुसागर मध्यस्थ इक्षुभक्षणलालस इक्षुचापातिरेक श्रीरिक्षुचापनिषेवित इंद्रगोप समान श्रीरिंद्रनील समद्युति इंदीवरदलस्यामा इंदुमंडल मंडितः इद्मप्रिय इडाभाग इडावानिंदिराप्रिय इक्ष्वाकु विघ्न विध्वंसी इति कर्तव्यतेप्सित ईशान मौलिरीशान ईशान प्रिय ईतिह ईशनात्रय कल्पांत ईहा मात्र विवर्जित उपेंद्र उडुभुन्मौलिरुडुनादकर प्रिय उन्नतानन उत्तुंग उदार स्त्रिद साग्रणी ऊर्जस्वानुष्मलमद ऊहापोहदुरासदः ऋग्यजन्ह सामनयन ऋद्धिसिद्धि समर्पक ऋजुचित्तैक सुलभो ऋणत्रय विमोचनः लुप्त विघ्नः स्वभक्तानां लुप्त सिक्त्यः सुरद्विषा लुप्श्रीर्विमुखार्चानां लूता विस्फोटनासन एकार पीठ मध्यस्थ एकपादकृतासनः एजिताखिल दैत्य श्रीरेधिताखिल संश्रय ऐश्वर्य निधिरेश्वर्यमयि कामुष्मिक प्रद ऐरम्मद समोन्मेष ऐरावत समाननः ओंकार वाच्य ओंकार ओजस्वानौषधीपति औदार्य निधिरोद्धतै धैर्य औन्नत्यनः समः अंकुशः सुरनागानामंकुशाकार संस्थित अनः समस्त विसर्गांत पदेषु परिकीर्तितः कमंडलुधरः कल्पः कपर्दी कलभाननः कर्म साक्षी कर्मकर्ता कर्माकर्म फलप्रद कदंब गोलकाकारः कूष्माण्डगणनायक कारुण्यदेहः कपिलः कदकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गः खान्तान्तहस्तः खनिर्मलः खल्वाटस्युङ्गनिलय खट्वांगी खदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्य सुधार्णव गद्यगान प्रियो गर्जो गीतगीर्वाण पूर्वज गुह्याचाररतो गुह्यो गुह्यागमनिरूपित गुहासयो गुडाब्धिस्थो गुरुगम्यो गुरुगुरुमः घंटाघर घरिकामाली घटकुंभो घटोदरः नकारवाच्यो माकारो मकाराकार सुंडभृत् चंडश्चंडेश्वश्चंडी चंडेसश्चंड विक्रम चराचर पिता चिंतामणिश्चर्वणलालस छंदश्चंदोद्भवश्चंदो दुर्लक्ष्यश्चंद विग्रह जगद्यो निर्जगत साक्षी जगदीशो जगन्मयः जप्यो जप परो जाप्यो जिह्वा सिंहासन प्रभु स्रवद्गंडोल सद्धानधंकार भ्रमराकुल टंकार स्फार सम्राष्टंकार मणिनूपुर तद्वयी पल्लवांतस्थ सर्वमंत्रेषु सिद्धिदः डिंडिमुंडो डाकिनीसो डामरो डिंडिम प्रियः दक्कानिनादमुदितो ढौंको डुंढि विनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपित तारकांतर संस्थानस्तारकस्तारकांतक स्थाणुः स्थाणुप्रियः स्थाता स्थावरं जंगमं जगत् दक्षेण न प्रमथनो दाता दानं दमोदया दयावान्दिव्य विभवो दंडभृद्दंडनायक दंत प्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्वीपघटो देवार्धनरुगजाकृति धनं धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैक प्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनि प्रकृति चीत्कारो ब्रह्मांडावलिमेखल नंद्यो नंदिप्रियो नादो नाद मध्य प्रतिष्ठित निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः
परम व्योम परम धाम परमात्मा परम पदम परात्परः पशुपतेः पशुपास विमोचनः पूर्णानन्दः परानन्दः पुराण पुरुषोत्तम पद्म प्रसन्नवदन प्रणतानाननासन प्रमाण प्रत्ययातीत प्रणतार्ति निवारण फणिहस्तः फणिपतः फूत्कारः फणितप्रियः बाणाचितांघ्रियुगलो बालकेलिकुतूहली ब्रह्म ब्रह्मार्चित पदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रिय बृहन्नादाग्रे चीत्कारो ब्रह्मांडावली मेखला भ्रूक्षे पदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मंत्रो मंत्रपतिर्मंत्री मदमत्तो मनोमयः मेखलाहीश्वरो मंदगतिर्मंदनभेक्षण महाबलो महावीर्यो महाप्राणो महामनाः यन्नो यन्नपतिर्यन्न गोप्ता यन्न फलप्रदः यशस्करो योगगम्यो यान्निको याजकप्रियः रसो रसप्रियो रस्यो रंजको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः लासप्रियो लास्यपरो लाभकृल्लोकविसृत वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रनिवारण विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्म समप्राप्यः शम्भुशक्तिगणेश्वर शास्ता शिखाग्रनिलयः शरण्यः शम्बरेश्वरः षडऋतुकुसुमसृग्वी षडाधारः षडक्षरः संसार वैद्यः सर्वन्नः सर्वभेषज भेषजम् सृष्टिस्थितिलयं क्रीडा सुरकुंजर भेदकः सिंदूरित महाकुंभ सदसद्भक्तिदायक साक्षी समुद्र मदनः स्वयं वेद्यः स्वदक्षिणः स्वतंत्रः सत्यसंकल्पः सामगानरतः सुखी हंसो हस्तिपिशाची सो हवनं हव्यकव्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखामन्त्रमध्यग क्षेत्राधिपः क्षमाभर्ता क्षमा क्षमपरायण क्षिप्रक्षेमकर क्षेमानन्दः क्षोणीसुरद्रुम धर्मप्रदो तदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रद आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववस्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तंभो रुष्टचित्तप्रसादन पराभिचारसमनो दुन्हकः बन्धमोक्षदः लवस्तृटः कलाकाष्ठा निमेषस्तत्परक्षण घटी मुहूर्तः प्रहरो दिवा नक्तमहर्निशम् पक्षो मासर्त्वयनाब्दयुगं कल्पो महालयः रासिस्तारा तिथिर्योगो वारः करणमंसकम् लग्नं होरा कालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशी रविः कालः सृष्टः स्थितिर्विश्वं स्थावरं जंगमं जगत् भूरापोऽग्निर्मरुद्व्योमाहंकृति प्रकृतः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्त्यः सदाशिवः त्रिदशः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्ध विद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः सांख्यं पातंजलं योगं पुराणानि श्रुत्यः स्मृत्यः वेदांगानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गांधर्वं काव्यनाटकम् वैखानसं भागवतं मानुषं पांचरात्रकम् शैवं पाशुपतं कालामुखं भैरवशासनम् शाक्तं वैनायकं सौरं जैनमार्हत्संहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनम् बंधो मोक्षः सुखं भोगो योगः सत्यमनुर्मः स्वस्ति हुं फट् स्वधा स्वाहा स्रोषट् वोषट् वषण् नमः
ज्ञानं विज्ञानमानन्दो बोधः संवित्समो समः। एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एको नैकस्वरूपधृक् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायक त्रिगुणात्मा त्रिलोकादिस्त्रिसित्तीसस्त्रिलोचन चतुर्विधवचो वृत्ति परिवृत्ति प्रवर्तक चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः चतुर्विधोपायमश्चतुर्वर्णाश्रमाश्रय चतुर्धी पूजन प्रीतश्चतुर्धी तिथि संभव पंचाक्षरात्मा पंचात्मा पंचास्यः पंचकृत्तमः पंचाधारः पंचवर्णः पंचाक्षरपरायणः पंचतालः पंचकरः पंचप्रणवमातृकः पंचब्रह्ममय स्फूर्ति पंचावरणवारितः पंचभक्षप्रियः पंचबाणः पंचशिखात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारित षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदोरः षट्कर्मा षड्गुणः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डल सप्तस्वर्लोकमुकुट सप्तसप्तिवरप्रद सप्ताङ्गराज्यसुखद सप्तर्षिगणवदित सप्तच्छन्दोनिधि सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासार सप्तमातृनिषेवित सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभरुदष्टपत्राम्बुजासन अष्टशक्तिसमान श्रीरष्टैश्वर्यप्रवर्धन अष्टपीठोपपीठ श्रीरष्टमातृसमावृत अष्टभैरवसेव्योष्टवसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रिय अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायक नवनागासनाध्यासी नवनिध्यनुशासित नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनादमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवित नवरत्नविचित्रांगो नवशक्तिशिरोद्धरुत दशात्मको दशभुजो दशदिक्पतिवन्दित दशाध्यायो दशप्राणो दशेन्द्रियनियामक दशाक्षरमहामन्त्रो दशासाव्यापि विग्रह एकादशमहारुद्रैस्तुतश्चैकादशाक्षर द्वादशद्विदशाष्टादिदोर्दण्डास्त्रनिकेतन त्रयोदशभिदाभिन्नो विश्वेदेवाधिदेवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभु चतुर्दशाद्यविद्याढ्यश्चतुर्दशजिदत्पति साम पंचदशः पंचदशीसीतां सुनिर्मला तिदि पंचदशाकारस्तिद्या पंचदशार्चितः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मक कला सप्तदशी सप्तदश सप्तदशाक्षर अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादश ओषधि सुष्टिरष्टादश विधि स्मृतः अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविद अष्टादशान्न सम्पत्तिरष्टादश विजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लव चतुर्विंशतितत्त्वात्मा पञ्चविंशाखय पुरुष सप्तविंशतितारेश सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रद षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मक पञ्चाशद्विष्णुशक्तिश पञ्चाशन्मातृकालय द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षर संश्रय पंचाशदक्षर श्रेणी पंचाशद्रुद्र विग्रह चतुष्षष्टि महासिद्धियोगिनी वृंदवदित नमदे कोन पंचाशन्मरुद्वर्ग निरर्गल चतुष्षष्ट्यर्ध निर्णेता चतुष्षष्टि कलानिधि अष्टषष्टि महातीर्थ क्षेत्र भैरव वंदिता चतुर्नवति मंत्रात्मा षण्वत्यधिक प्रभु शतानंदः शतधृतः शतपत्रायते क्षण
शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्य सहस्राक्षबलापः दशसहस्रफणिभृत्फणिराजकृतासन अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठित लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशक चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकास कोटिचन्द्रांशु निर्मल शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धर सप्तकोटिमहामन्त्रमन्त्रितावयवद्युति त्रयस्त्रिंशत्कोटिसुरश्रेणिप्रणतपादुक अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुत इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञाधृतः कान्तः सौभाग्यमभिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्सम्मननं विश्वसंवादो वेदपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपाद् भवेत् वस्यं चतुर्विधं विश्वं जपादस्य प्रजायते राण्डो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वस्यार्धे सदासस्तस्य जायते धर्मार्धकाममोक्षाणामनायासेन साधनम् साकिनीडाकिनीरक्षोयक्षग्रहभयापहम् साम्राज्यसुखदं सर्वसपत्नमदमर्दनम् समस्तकलहध्वंसी दग्धबीजप्ररोहणम् दुन्हस्वप्नशमनं क्रुद्धस्वामिचित्तप्रसादनम् षड्वर्गाष्टमहासिद्धित्रिकालनानकारणम् परकृत्यप्रसं परचक्रप्रमर्दनम् संग्राममार्गे सवेषामिदमेकं जयावहम् सर्ववन्ध्यत्वदोषघ्नं गर्भरक्षैककारणम् पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदम् देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गेहं जहाति श्रीरेत्रायं जप्यते स्तवः क्षयकुष्ठप्रमेहार्सभगन्धरविषूचिका गुल्मं प्लीहानं समानमतिसारं महोदरम् कासं श्वासमुदावर्तं शूलं सोफामयोदरम् शिरोरोगं वमिं हिक्कां गण्डमालामरोचकम् वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तुविषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगदोषादिसम्भवम् सर्वं प्रशमयत्यासु स्तोत्रस्यास्य सकृज्जपः प्राप्यते स्य जपात्सिद्धः स्त्रीशूद्रैः पतितैरपि सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये महागणपतेः स्तोत्रं सकामः प्रजपन्निदम् इच्छया सकलान् भोगानुपभुज्यः पार्थिवान् मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमे चन्द्रेन्द्रभास्करोपेन्द्रब्रह्मसर्वादिसद्मसु कामरूपः कामगतः कामदः कामदेश्वरः भुक्त्वा यथेप्सितान् भोगानभीष्टै सह बन्धुभ्यः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्रनिर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात्पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेशतत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंयुता निरन्तरे निराबाधे परमानन्दसंनिते विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृते
यो नामभिर्हुतैर्दत्तै पूजयेदर्चयेन्नर राजानो वस्यतां यान्ति रिपवो यान्ति दासताम् तस्य सिद्ध्यन्ति मन्त्राणां दुर्लभाश्चेष्ट सिद्धय मूलमन्त्रादपि स्तोत्रमिदं प्रियतमं मम नभस्ये मासी शुक्लायां चतुर्ध्यां मम जन्मनि दूर्वाभिर्नामभि पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण कुर्यात् भक्ति सुसंयुता तस्येप्सितं धनं धान्यमैश्वर्यं विजयो यशः भविष्यति न संदेहः पुत्रपौत्रादिकं सुखम् इदं प्रजपितं स्तोत्रं पठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टं भिवन्दितम् इहामुत्र च विश्वेषां विश्वैश्वर्यप्रदायकम् स्वच्छन्दचारिणाप्येष येन सन्धार्यते स्तवः स रक्ष्यते शिवोद्भूतैर्गणैरध्यष्टकोटिभिः लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम् दानैरसेशैरखिलैर्व्रतैश्च तीर्थैरसेशैरखिलैर्मखैश्च न तत्फलं विन्दति यद्विनैः सहस्रनामस्मरणेन सद्य।